शङ्करगुरुस्तोत्रं वेदधर्मपरिप्रतिष्ठितिकारणं यति पुङ्गवं केरलेऽप्य उपस्थितं भरतैकखण्डसमुद्वरम् आहिमाद्रिपरापरोक्षितवेदतत्त्वविबोधकं संश्रये गुरुशङ्करं भुवि शङ्करं मम शङ्करं श्रोतयज्ञसुलग्नमानसयज्वनां महितात्मनां चीर्णकर्मफलादिसन्धि निरासनेशसमर्पणं निस्तुलं परमार्थदं भवतीति बोधनदायकं संश्रये गुरुशङ्करं भुवि शङ्करं मम शङ्करं षण्मतं बहुदैवतं भवितेति भेदधिया जनाः क्लेशमाप्य निरन्तरं कलहायमानविधिक्रमं माद्रियद्वहिमिहास्ति दैवतमेकमित्युनबोधदं संश्रये गुरुशङ्करं भुवि शङ्करं मम शङ्करम् आदिमं पदमस्तु देवशिशेविषा परिकीर्तना नन्तनाम सुविस्तरेण बहुस्तव प्रविधायकं तन्मनोज्ञपदेषु तत्त्वसुधायकं करुणाम्बुधिं संश्रये गुरुशङ्करं भुवि शङ्करं मम शङ्करं बादरायण मौनि सन्ततसूत्रभाष्य महाकृतिं ब्रह्मनिर्दयमन्यदास्ति मृषेति सुस्तुतिबोधदं स्वीयतर्कबलेन निर्जितसर्ववादिमहापटुं संश्रये गुरुशङ्करं भुवि शङ्करं मम शङ्करम् आश्रयं परमं गुरोरथ लप्स्यते स्त्वनादितः शङ्करस्य गुरोर्वचः सुनिबोधर्महति भक्तिमान् प्रज्ञयोत्तमभावुकं तु लभेय यत्कृपया हितं संश्रये गुरुशङ्करं भुवि शङ्करं मम शङ्करम्।